बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद्भागवते द्वादश स्कंधे अथ दशमो अध्यायः। श्रीसूत उवाच। स एवमनुभूयेदं नारायण विनिर्मितं वैभवं योगमायायास्तमेव शरणं ययौ। श्री मार्कंडेय उवाच। प्रपन्नोऽस्म्यङ्घ्रिमूलं ते प्रपन्ना भयदं हरे यन्माययापि विबुधा मोहयन्ति ज्ञानकाशया। श्रीसूत उवाच। तमेवं निभृतात्मानं व्रसेण दिवि पर्यटन् रुद्राण्या भगवान् रुद्रो ददर्श स्वगणैर्वृतः। अथो मातं ऋषिं वीक्ष्य गिरिशं सम्भाषत पश्येमं भगवन् विप्रं निभृतात्मेन्द्रियाश्रयम्। निवृतो दझश्व्रातं वातापाये यथार्णवं कुर्वश्य तपसः साक्षात् संसिद्धिं सिद्धिदो भवान्। श्री भगवान् उवाच। नैवेच्छत्याशिषः क्वापि ब्रह्मर्षिर्मोक्षमप्युत भक्तिं परां भगवती लब्धवान् पुरुषे व्यये। अथापि संवदिष्यामो भवान्येतेन साधुना अयं हि परमो लाभो नृणां साधु समागमः। श्रीसूत उवाच। इति उक्त्वा तमुपेयाय भगवान् ससतां गतिः ईशानः सर्ववेद्यानाम् ईश्वरः सर्वदेहिनां तयोरागमनं साक्षात् ईशयोर्जगदात्मनोः न वेदरुद्धधीवृत्तिरात्मानं विश्वमेव च। भगवांस्तदभिज्ञाय गिरीशो योगमायया आविशत्तद्गुहाकाशं वायुश्छिद्रमिवेश्वरः आत्मन्यपि शिवं प्राप्तं तीडित्पिङ्गजटाधरं त्र्यक्षं दशभुजं प्रांशुम् उद्यन्तमिव भास्करं व्याघ्रचर्माम्बरधरं शूलखट्वाङ्गचर्मभिः अक्षमालाडमरु कपालासिधुनः सह अक्षमालाडमरुक कपालासिधनुः सह बिभ्राणं सहसा भातं विचक्षे हृदि विस्मितः किमिदं कुत एवेति समाधेर्विरितो मुनिः। नेत्रे उन्मील्य ददृशे सगणं सोमयागतं रुद्रं त्रिलोकैकगुरुं ननाम शिरसा मुनिः। तस्मै सपर्यां व्यदधात् सगणाय सहोमया स्वागतासनपार्घ्यार्घ्य गन्धश्रगधूपदीपकैः आह चात्मानुभावेन पूर्णकामस्य ते विभो करवां किमीशान् येनेदं निर्वृतं जगत्। नमः शिवाय शान्ताय सत्वाय प्रम्रडाय च रजोजुषेऽप्य घोराय नमस्तुभ्यं तमोजुषे। श्रीसूत उवाच। एवं स्तुतः स भगवान् आदिदेवः सतां गतिः परितुष्टः प्रसन्नात्मा प्रहसन्तं भाषत। श्री भगवान् उवाच।
वरं वृणीष्व नः कामं वरदेशा वयं त्रयः अमोघं दर्शनं येषां मर्त्यो यद् विन्दते मृतं ब्राह्मणाः साधवः शान्ता निसङ्गा भूतवत्सलाः एकान्तभक्ता अस्मासु निर्वैराः समदर्शिनः सलोका लोकपालास्तान् वन्दन्त्यर्चन्त्य उपासते अहं च भगवान् ब्रह्मा स्वयं च हरिरीश्वरः न ते मयि अच्युतेजे च भेदामन्वपि चक्षुते नात्मनश्च जनस्यापि तद्युष्मान्वयमीमहे न ह्यं मयानि तीर्थानि न देवाश्चेतनोज्झिताः ते पुनन्त्युरुकालेन यूयं दर्शनमात्रतः ब्राह्मणेभ्यो नमस्यामो येष्मद्रूपं त्रयीमयं बिभ्रत्यात्मसमाधान तपः स्वाध्याय संयमैः श्रवणात् दर्शनात् वापि महापातकिनोऽपि वः शुद्धेरन्त्यजाश्चापि किमु सम्भाषणादिभिः। श्रीसूत उवाच इति चन्द्रललामस्य धर्मगुह्योपबृंहितं वचोऽमृतायनं ऋषिर्नात्रप्यत्कर्णयोः पिबन् सचिरं मायया विष्णुर्भ्रमितः कर्षितो भृशं शिववाग्मृतध्वस्त क्लेशपुञ्जस्तमब्रवीत्। श्री ऋषिरुवाच अहो ईश्वरलीलेयं दुर्विभाव्या शरीरिणां यन्नमन्ति श्रितव्यानि स्तुवन्ति जगदीश्वराः धर्मं ग्राहयितुं प्रायः प्रवक्तारश्च देहिनाम् आचरन्त्यनुमोदन्ते क्रियमाणं स्तुवन्ति च नैतावता भगवतः स्वमायामयवृत्तिभिः न दुश्चेतानुभावस्तैर्मायिनः कुहकं यथा सृष्ट्वेदं मनसा विश्वम् आत्मनानुप्रवेश्य यः गुणैः कुर्वद्भिराभाति कर्तेव स्वप्नदृग् यथा तस्मै नमो भगवते त्रिगुणाय गुणात्मने केवलायाद्वितीयाय गुरुवे ब्रह्ममूर्तये कम्ब्रणेनु परं भूमन् वरं त्वद्वरदर्शनात् यद्दर्शनात् पूर्णकामः सत्यकामः पुमान् भवेत् वरमेकं वृणेथापि पूर्णात् कामाभिवर्षणात् भगवत्यच्युतां भक्तिं तत्परेषु तथा त्वयि। श्रीसूत उवाच इत्यर्चितोऽभीष्टस्तश्च मुनिना सूक्तया गिरा तमाह भगवान् सर्वया चाभिनन्दितः कामो महर्षे सर्वोऽयं भक्तिमास्त्वमधोक्षजे आकल्पान्ताद् यशः पुण्यम् अजरामर्ता तथा ज्ञानं त्रैकालिकं ब्रह्मन् विज्ञानं च विरक्तिमत् ब्रह्मवर्चस्विनो भूयात् पुराणाचार्यतास्तु ते। श्रीसूत उवाच एवं वरान् समुनये दत्त्वा गात्रक्ष ईश्वरः देव्यै तत्कर्म कथयन् ननुभूतं पुरा मुना सोऽप्यवाप्त महायोग महिमा भार्गवोत्तमः विचरत्यधुनाप्यद्धा हरावेकान्ततां गतः अनुवर्णितमेतत्
मार्कण्डेयस्य धीमतः अनुभूतं भगवतो मायावैभवम् अद्भुतम् एतत् केचिद् विद्वांसो मायासंसृतिमात्मनः अनाद्यावर्तितं नृणां कदाचित् कं प्रचक्षते य एवमेतद् भृगुवर्ये वर्णितं रथाङ्गपाणेरनुभावितुं संस्रावये संशृणुयादु तावुभौ तयोर्न कर्माशय संसृतिर्भवेत्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे 10वां अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ 11 अध्यायः। श्री शौनक उवाच अथेममर्थं पृच्छामो भवन्तं बहुवित्तमं समस्ततन्त्राधन्ते तंत्रराद्धान्ते भवान् भागवत तत्त्ववित् तंत्रिकाः परिचर्यायां केवलश्रेयः पते अङ्गोपाङ्गायुधा कल्पयन्ति यथा चयैः तन्नो वर्णय भद्रं ते क्रियायोगं बुभुत्सुताम् येन क्रिया नैपुणेन मर्त्यो यायादुमर्त्यताम्। श्रीसूत उवाच नमस्कृत्य गुरून् वक्ष्ये विभूतिर्वैष्णवीरपि याः प्रोक्ता वेदतन्त्राभ्याम् आचार्यैः पद्मजादिभिः मायाद्यैर्नवभिस्तत्त्वैः सविकारमयो विराट् निर्मितो दृश्यते यत्र सचित्के भुवनत्रयम् एतद्वै पौरुषं रूपं भूः पादौ द्यौः शिरो नभः नाभिः सूर्योक्षिणी नासे वायुः कर्णौ दिशः प्रभोः प्रजापतिः प्रजनन्मपानो मृत्युरीशितुः प्रजापतिः प्रजनन्मपानो मृत्युरीशितुः तद्वाहवो लोकपाला मनश्चन्द्रो भ्रुवौ यमः लज्जोत्तरो धरो लोभो दन्ता ज्योत्स्ना इष्मयो भ्रमः रोमाणि भूरुहा भूम्नो मेघाः पुरुषमूर्धजाः यावानयं वै पुरुषो यावत्या संस्थया मितः तावान् सावपि महापुरुषो लोकसंस्थया कौस्तुभव्यपदेशेन स्वात्मज्योतिर्बिभर्त्यजः तत्प्रभाव्यापिनी साक्षात् श्रीवत्समूर्षा विभु स्वमायां वनमालाख्यां नानागुणमयीं दधत् वासश्छन्दोमयं पीतं ब्रह्मसूत्रं त्रिव्रतस्वरम् बिभर्ति सांख्यं योगं च देवो मकरकुण्डले मौलिं पदं पारमेष्ठ्यं सर्वलोकाभयङ्करम् अव्याकृतम् अनन्ताख्यम् आसनं यदधिष्ठितः धर्मज्ञानादिभिर्युक्तं सत्वं पद्ममिहोच्यते ओजःसहो बलयुतं मुख्यतत्त्वं गदां दधत् अपां तत्त्वं तरवरं तेजस्तत्त्वं सुदर्शनं नभो निभं नवस्तत्त्वम् असिं चर्वतमोमयम् नभो निभं नवः तत्त्वमसि चर्मतमोमयं कालरूपं धनुः शार्गं
कालरूपं धनुः सार्गं ततः कर्ममयी शुद्धिम् इन्द्रियाणि सरानाहुर् आकुतिरस्य स्यन्दनं तन्मात्राण्यस्याभिव्यक्तिं मुद्रयार्थक्रियात्मतां मण्डलं देवयजनं दीक्षा संस्कार आत्मनः परिचर्या भगवत् आत्मनो दुरितक्षयः। भगवान् भगशब्दार्थं लीलाकमलम् उद्वहन् धर्मं यशश्च भगवांश्चामरव्यजने भजत आतपत्रं तु वैकुण्ठं द्विजाधामा कुतो भयं त्रिवृद्वेदः सुपर्णाख्यो यज्ञं वहति पूरुषम् अनपायनी भगवती श्रीसाक्षादात्मनो हरेः विश्वक्सेनस्तन्त्रमूर्तिर्विदितः पार्षदाधिपः नन्दादयोष्टौ द्वास्थाश्च तेणीमाद्या हरेर्गुणाः वासुदेवः संकर्षणः प्रद्युम्नः पुरुषः स्वयं अनिरुद्ध इति ब्रह्मन् मूर्तिव्यूहोऽभिधीयते सविश्वस्तैजसः प्राज्ञस्तुरीय इति वृत्तिभिः अर्थेन्द्रियासयज्ञाने भगवान् परिभाव्यते अङ्गोपङ्गायुधाकल्पैर्भगवांस्तच्चतुष्टयम् बिभर्ति स्म चतुर्मूर्तिर्भगवान् हरिरीश्वरः द्विजऋषभसा एष ब्रह्मयोनिः स्वयं दृक् स्वमहिं परिपूर्णौ मायया च स्वयैतत् सृजति हरति पातीत्या सृजति हरति पातीत्याख्यानाव्रताक्षो विव्रत इव निरुक्तस्तत्परैरात्मलभ्यः श्रीकृष्ण कृष्ण सख वृष्णिरसभावनिधो श्रीकृष्ण कृष्ण सख वृष्णिरसभावनिधृ ग्राजन्यवंशदहनान् अपवर्गवीर्य गोविन्द गोपवनिता व्रजभृत्यगीत तीर्थश्रवः श्रवणमङ्गल पाहि भृत्यान् य इदं कल्य उत्थाय महापुरुषलक्षणं तच्चित्तः प्रयतो जप्त्वा ब्रह्मवेदगुहाशयं श्रीशौनक उवाच सुको यदाह भगवान् विष्णुराताय शृण्वते सौरो गणो मासि मासि नानावशति सप्तकः तेषां नामानि कर्माणि संयुक्तानामधीश्वरैः ब्रूहि नः श्रद्धानां व्यूहं सूर्यात्मनो हरेः। श्रीसूत उवाच अनाद्य विद्यया विष्णोरात्मनः सर्वदेहिनां निर्मितो लोकतन्त्रोऽयं लोकेषु परिवर्तते एक एव हि लोकानां सूर्य आत्मादिकृद्धरिः सर्ववेद क्रियामूलं ऋषिभिर्बहुधोदितः कालो देशः क्रियाकर्ता करणं कार्यम् आगमः द्रव्यं फलमिति ब्रह्मन् नवधोक्तो जया हरिः। मध्वादिषु द्वादशसु भगवान् कालरूपधृक् लोकतन्त्राय चरति पृथक् द्वादशभिर्गणैः धाता कृतस्थलीहेतिर्वासुकीरथकृन्मुने पुलस्त्यस्तुम्बरुरिति मधुमासं नित्यमी
नयन्त्यमी अर्यमा पुलहोथौजाः प्रहेतिः पुञ्जिकस्थले नारदः कच्छनीरश्चा नयन्ते ते इष्ममाधवम् मित्रोत्रिः पौरुषेयोऽथ तक्षको मेनकाः रथश्वन् इति हेते शुक्रमासं न्ययत्यमी वसिष्ठो वरुणो रम्भा सहजन्यस्तथाहुः शुक्रश्चित्रश्वनश्चैव शुचिमासं नयन्त्यमी इन्द्रो विश्वावसुः श्रोता एलापत्रस्तथाङ्गिराः प्रम्लोचा राक्षसो वर्यो नभो मासं नयन्त्यमी विवस्वानुग्रसेनश्चा व्याघ्र आसारणो भृगुः अनुम्लोचा शङ्खपालो नभस्याख्यं नयन्त्यमी पूषा धनञ्जयो वातः सुषेणः सुरुचिस्तथा घृताची गौतमश्चेति तपोमासं नयन्त्यमी क्रतुर्वर्चा भरद्वाजः पर्जन्यः सेनजित्तथा विश्व ऐरावतश्चैव तपस्याख्यं नयन्त्यमी अथांशुः कश्यपस्ताक्षे ऋतसेनस्तथोर्वशी विद्युच्छत्तुर्महाशङ्खः सहोमासं नयन्त्यमी भगः स्फुर्जोरिष्ट नेमिरूर्ण आयुश्च पञ्चमः कर्कोटकः पूर्वचित्तिः पुष्यमासं नयन्त्यमी त्वष्टाऋचिकतनयः कम्बलश्च तिलोत्तमा ब्रह्मापेतोऽथ शतहृद् धृतराष्ट्र इशम्भराः विष्णुरश्वतरो रम्भा सूर्यवर्चास्वसत्यजित् विष्णुरश्वतरो रम्भा सूर्यवर्चाश्च सत्यजित् विश्वामित्रो मखापेत ऊर्जामासं नयन्त्यमी एता भगवतो विष्णुरादित्यस्य विभूतयः स्मरतां सन्ध्ययोर्नृणां हरन्त्यं हो दिने दिने द्वादशष्वपि मासेषु देवोऽसौ षड्भिरस्य वै चरन् समन्तात्तनुते परत्रेः च सन्मतिं सामर्ग्यजुर्भिस्तल्लिङ्गैर्ऋषयः संस्तुवन्त्यमुं गन्धर्वास्तं प्रगायन्ति नृत्यन्त्यप्सरसोग्रतः उन्नयन्ति रथं नागा ग्रामण्यो रथयोजकाः चोदयन्ति रथं पृष्ठे नैरतां बलशालिनः वालखिल्याः सहस्राणि षष्टिर्ब्रह्मर्षयो मलाः पुरतोऽभिमुखं यान्ति स्तुवन्ति स्तुतिभिर्विभुम् एवं यनादिनिधनो भगवान् हरिरीश्वरः कल्पे कल्पे स्वमात्मानं व्यूह्य लोकान् त्यजः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे आदित्यव्यूह विवरणं नाम 11 अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।